व्याहरेत् नमयिति पश्यात् नारायणायुपतिष्ठात् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेत् पञ्च अक्षराणि एतद् वै नारायणस्याष्टाक्षरम् पदम् योग वै नारायणस्याष्टाक्षरम् पदमध्येति अनपप्रः सर्वमाजुदेति विन्दते प्राजापत्यम् राजस्कोषम् गौपत्यम् ततोऽमृतत्वमस्तु ते ततोऽमृतत्वमस्तु तदिति हिरेवम् वेद इत्युपनिषत् हतकर्माण्याचाराध्यानगृह्यन्ते उदघेन पूर्वपक्षाः पुण्याकेश कार्याणि यज्ञोपवीतना आप्रदक्षिणम् चामुखिमाभागम् रघुवीरम् महाबलम् इति न महतारम् तम् रामम् छत्रावृताननम् तम् दृष्ट्वा शत्रुभन्तारम् महर्षीणाम् सुगावहम् बभुवहृता वैदेही वर्तारम् परिषत्सरे सर्वलोकशरण्यादराघवादमहात्मने निवेदतु माम् क्षिप्रम् विभीषणमुपस्थितम् तासामाविरभूतौरस्वजपादमुखाभुजाः पीताम्बरतरस्वग्वी साक्षान् मन्मथमन्मताः वैकुण्ठे तरे लोके श्यासार्धम् जगत्पदीः आस्ते विष्णुरुचिम् चात्मा भक्तैर्भागवतैः सह ज्योतिम् च विट्टर्भवनानि विट्टर्भदानि विट्टर्गिरजोतिषस्य नद्यः समुद्राश्च सजीव सर्वम् यदस्ति यन्नास्ति कविप्रभर्ह माझापि परमानन्दम् त्यक्त्वा वैकुण्ठमुत्तमम् स्वामि पुष्करणीतीरेरभजा सह मोदते वेङ्कटाद्रिसमम् स्थानम् ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेश समो देवो न भूतो न भविष्यति नमस्तस्मै वराहाय धीरजोद्धरते महीम् पुरवद्यगदोदसमेरु कणकणादते फाल्गुणे मासि भूनाजाम् उत्तरक्षेम् दुभासरे गोविन्दराजोपगवान् प्रातुरासीर्महामुने पद्मापद्मसरोमध्ये प्रसन्नवदने क्षण रातुरासीज्जगन्नाथम् पश्यन्ति प्रियदर्शन बोहिरादगिरिम् गत्वा स्वामि पुष्करणी तटे रमते रमदीकान्ते रमदीय சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீள்கடலோள் என்னும் புனையாம் மணிவிளக்காம் பூம்பட்டாம் புல்குமனையாம் திருமார்கரவு சென்னால் குடையாம் இருந்தால் சிங்காசனமாம் நின்னால் மரவடியாம் நீள்கடலோள் என்னும் புனையாம் மணிவிளக்காம் பூம்பட்டாம் புல்குமனையாம் திருமார்கரவு त्रिविक्रमत्वचरणाम्बुदध्वजमदीयमोद्दानमलङ्करिष्यति ॐ अखिलभुवनजन्मस्ते मङ्गादिलीले विनदविविदभूतवरासरक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणे श्रीनिवासे भवतु मम परस्मिन् सेमुषी भक्तिरूप परित्राणाय साधूनां विनाशाय च चतुष्कृताम् धर्मसंस्थापनार्थार सम्भवामि युगे युगे श्रीमाधवाङ्गदनित्यसेवा प्रेमाविलासधपदाङ्गुसपादभक्तम् कामाधिदातकरमात्मपदाश्रितानाम् रामानुजम् जतिपतिम् प्रणमामि मूर्ध्नाम् शरणमुपगतानाम् मानवानाम् सुराणाम् अभजभरदमीसम् सच्चिदानन्दरूपम् दिनकरशतकोटिप्रख्यकोटीररत्नम् दिलितपदाब्जम् भवते श्रीनिवासम् आदिदेवजगन्नाथपुराणपुरुषोत्तमाम् अनन्तदेवदेवेशा नमस्ते गरुडध्वजा श्रीनगर्याम् महापुर्याम् ताम्रपर्ण्युत्तरे तटे तिन्त्रिणीमूलधाम्ने श्रीशतगोपादमङ्गलम् तिस्पादादितवेङ्कटेशवरद श्रीमन्तशापारिधे स्वामिन् अद्भुतचर्यभागवमिदम् पञ्चाङ्गमागम्यताम् सौमुख्याद्भवदीयसन्निधिभवम् जसृण्वताम् देहिनाम् आरोग्यानि ममोघसम्पदपदे कुर्वन्ति सर्वे ग्राहाः अद्योदय सृणतमार्ताण्डमण्डलतदाधि स्वस्ति श्रीचान्द्रमाणेन श्रीहेमलम्भिनाम संवत्सरः दक्षिणाजनम् वर्ष ऋतुः भाद्रपदमासः आङ्ग्लसंवत्सरम् 2017 నేడు ఆగస్టు నెల 24వ తేదీ కాబట్టి నెల 8వ తేదీ గురువారము తదీయ 38 37 ఉత్తర ఫల్గురి నక్షత్రం 24 55 సాధ్యం నామయోగము 53 5 తైతుల కరణము
తొమ్మిది పదహైదు శ్రీ వరాహ జయంతి భోగ్యం నాలుగు నాలుగు రేపటి దినం ఆగస్టు నెల ఇరవై ఐదవ తేదీ ఆవడి నెల తొమ్మిదవ తేదీ శుక్రవారము చవితి ముప్పై ఎనిమిది నలభై హస్త నక్షత్రం ఇరవై ఆరు ఇరవై ఐదు శుభం నామజాగము యాభై నలభై వనటికరణము ఎనిమిది ముప్పై ఏడు వినాయక చవితి శ్రీ కపిలేశ్వర స్వామి సన్నిధిలో వినాయకోత్సవం సామవేద ఉపాకర్మ భోగ్యం మూడు యాభై నాలుగు పునఃశ్రవణము నేడు ఆగస్టు నెల ఇరవై నాలుగవ తేదీ ఆవడి నెల ఎనిమిదవ తేదీ గురువారము తదీయా ఉత్తర పల్గొని నక్షత్రం సాధ్యం నామయోగం తైతులకరణం శ్రీ వరాహ జయంతి భోగ్యం నాలుగు నాలుగు కాలే వర్షతు పర్జన్యగా పృథివీ సస్యశాలిని దేశాజం క్షోభరహితో బ్రాహ్మణ సంతునిర్భరాహ స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిమగేసాః గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం లోకా సమస్త సుఖినో భవంతు. శ్రీవారి యాదాస్తి తిరుమల తిరుపతి దేవస్థానం జమచెట్ట 20